सर्वज्ञ सिद्धाय बुद्धाय मणि परम शुभ त्रिलोक मही अनंत वीर अनंत शुभ सिद्धाय बुद्धाय त्रिलोक वंशकरा सत्य ज्ञान सत्य ब्राह्मण धरण्य पण मंडल मंडित ऋषि गार्ग शावक शाविका प्रमुख चतुर संगुप सर्वनाशनाय घाती कर्मनाशनाय अघाती कर्मनाशनाय अबाधम अस्माकं श्रेष्ठी श्रीमान गौरव जी रजनी जी मेलू जी एवं समस्त वैदरम संयुक्त परिवार एवं श्रेष्ठी श्रीमान शुभम जी रविकांत जी रिंकी जी सविता जी एवं श्रेष्ठी श्रीमान मीना जी अशोक जी आगरा निवासना सपरिवार एवं श्रेष्ठी श्रीमान अभिषेक पास जी अभिषेक मवई जी के स्वास्थ्य लाभ हेतु एवं आरोग्यार्थम च एवं अरिष्ट निवारणार्थम एवं व्याधिम धनंतो व्याधिम धनंतो व्याधिम धनंतो एवं समस्त सुनने वाले देखने वाले एवं स्मरण करने वाले सपरिवार व्याधिम धनंतो व्याधिम धनंतो व्याधिम धनंतो नंदम छिन अति कामम छिन बलिकामं छिन क्रोधं पापं वैरं च छिन सर्वभयं छिन सर्व अग्निभयं छिन सर्ववायु छिन सर्व गजमानं छिन सर्व अश्वमानं छिन सर्व गुलमानं छिन सर्व महिषमानं छिन सर्व धन वृक्ष लता पुष्प मार्यम छिन सर्व पद्म मार्यम छिन सर्व राष्ट्र मार्यम छिन सर्व देश मार्यम छिन सर्वगृह वेता शाकली डाकनी बयानी छिन सर्वेदनियम छिन सर्वमोहनीयम छिन सर्वकामाष्टकम छिन ओम सदस्य महाराज मम चक्र कर्म तत् सत्य तेजवल शौर्य शांति पूर्ण पूर्ण सर्व जीवानंदनम कुरु कुरु सर्व जनानंदनम कुरु कुरु सर्व भव्यानंदनम कुरु कुरु सर्व गोकुलानंदनम कुरु कुरु सर्व ग्राम नगर खेत करवट मट्टम पत्ता दो धारा वर्षणम श्री शांति सदास्तु शमस्तु सदास्तु नित्यम आरोग्यमस्तु पुष्टिरस्तु। एवं राजनीतिक भारतीय राजनीतिक विकल्प पार्टी के कार्यकर्ता एवं समस्त देखने वाले सुनने वाले सपरिवार एवं श्रेष्ठ श्रीमान रविकांत जी शुभम जी रिंकी जी सविता जी एवं समस्त ज्ञान धर्म गुरुकुल के छात्र छात्रा सपरिवार व्याधिम धनंतो व्याधिम धनंतो व्याधिम धनंतो शांति शिरोदित जनेश्वर शासनाना शांति निरंतर तपो भव भाविताना शांति कसाय जय जम्बित वैभवाना शांति महिमावत भोमवाना सपूजकानां प्रतिपालकानां यतेन सामान्य तपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञा करोतु शान्तिं भगवान् जिनेन्द्र करोतु शान्तिं भगवान् जिनेन्द्र करोतु शान्तिं भगवान् जिनेन्द्र। बोलिए 1008 परिवार श्री शांतिनाथ भगवान की जय। संसार।